नागाधीश्वर विष्टराम फणिपणो तौ सोरुरत्नावलिं बास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वर भैरवाङ्कनिलयां पद्मावतीं चिन्तये। अथ षष्ठोऽध्यायः ऋषिरुवाच इत्याकर्ण्य वचो देव्या सदूतो मर्षपूरित समाचष्ट समागम्य दैत्यराजाय विस्तरा तस्य दूतस्य तद्वाक्य मा कर्ण्यासुरराट्टत सक्रोधः प्राह दैत्याना मधीपं धूम्रलोचनम् हे धूम्रलोचनाशु त्वं स्वसैन्य परिवारित तामानय बलाद्दुष्टां केशाकर्षण विह्वलां तत्परित्राणदः कश्चिद् यदीवोत्तिष्ठते पर सहन्त व्योमरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्या सहस्राणां मसूराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवी तुहीनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षण विह्वलां। देव्योवाच दैत्येश्वरेण प्रहितो बलवां बलसंवृता बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सुव्यधावत्ता मसुरो धूम्रलोचन हुंकारेणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्य मसुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णै तथा शक्ति परश्वधै ततो धुतसटः कोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो दिव्यः स्ववाहन कांश्चित्करप्रहारेण दैत्यनाश्येन चापराम् आक्रांत्य चाधरेणान्यान् स जघान महासुरान्
केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठा दन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणां देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्नं देवी केसरिणा ततः चुकोपदैत्याधिपति शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदाशेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् श्री मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्यासन्तु जगदम्बार्पणमस्तु।